वन्दे मदनानन्दसंयुतं श्रीकृष्णानन्दपर्याप्तं शारदाक्षेत्रसुस्थितं वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दळम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् वागर्गथाविव सम्पृक्तौ वागर्गथप्रतिपतये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित् तं नृसिंहमहं भजे। सकुङ्कुमविलेपनामलिकचुम्बिकसूरिका समन्दहसिते क्षणां आशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषोज्ज्वलाम् जपाकुसुमभासुराम् जपविधौ स्मरेदम्बिकाम्। श्री दत्ता जय दत्ता जय जय दत्ता श्री दत्ता श्री दत्ता जय दत्ता जय दत्ता श्री दत्ता जय दत्ता जय जय दत्ता श्री दत्ता श्री दत्ता जय दत्ता जय जय दत्ता श्री दत्ता।